प्रधानमंत्री नरेन्द्र मोदी संयुक्त राज्य अमेरिका मिस्र देशयो यात्रार्थं गतवान। अमेरिकीय कांग्रेस इत्येतस्य संयुक्तोपवेशनं संबोधयिष्यति। जो बाइडेन इत्यनेन सह वार्तावधौ द्विपक्षीय रक्षा सहयोगस्य सुदृढीकरणे भविष्यति बलम्। प्रधानमंत्री मोदी संयुक्त राष्ट्र मुख्यालये अन्ताराष्ट्रिय योग दिवस समारोहस्य नेतृत्वं करिष्यति। प्रधानमन्त्रिणः यात्रया व्यापार निवेशयोः नूतन मार्गोद्घाटनं भविष्यति। प्रधानमन्त्रिणः ऐतिहासिकीं यात्राम् उद्दिश्य अमेरिका वास्तव्येषु महान् उत्साहः। प्रधानमन्त्री मोदी आभारं प्रकटितवान्। विभिन्न समुदायेभ्यः समागताः सूचनाः भवतां समक्षम् उपस्थापयन्ति। तत्र स्थिताः अस्माकं वार्ताहराः। देशस्य विविध भागेषु रथयात्रायाः शुभारम्भः अद्य प्रभृति। भगवतः जगन्नाथस्य, भगवतः बलभद्रस्य, देव्याः सुभद्रायाः च प्रदर्श्यमानानि निदर्शनानि। केन्द्रीय गृहसहकारिता मन्त्री अमितशाहः अहमदाबादे मंगलारतिं सम्पाद्य यात्रायां सम्मिलितवान्। केन्द्रीय रेलमन्त्री अश्विनी वैष्णवः अपि पुरी रेलस्थात्रे यात्रिभिः समं समाचरितं मेलनम्। पुणे नगरे G20 शिक्षा कार्यकारी समूहस्य मंत्रणा। साक्षरता बहुभाषावाद शिक्षकाणां क्षमता निर्माण संबद्धेषु विषयेषु विमर्शः विधीयमानः। तत्रैव महाबलीपुरस्थले G20 सतत वित्त कार्यसमूहस्य मंत्रणायां कार्बन अल्पतामालक्ष्य संजातः विचारः। बर्लिन नगरे अनुवर्तमानायां विशिष्ट ओलंपिक विश्व खेल प्रतियोगितायां भारतीय विशालस्य अद्भुतं प्रदर्शनम्। विशालः पावर लिफ्टिंग स्पर्धायां रजत पदक चतुष्कं प्राप्तवान्। भारतीय महिला खड्ग क्रीडिका भवानी देवी इतिहासं रचितवती। एशियाई फेंसिंग चैंपियनशिप इति स्पर्धायां जितं कांस्य पदकं। प्रतियोगितायां पदक विजेत्री प्रथमा एषा भारतीया अस्ति भवानी देवी। ऑस्ट्रेलिया इंग्लैंड योहो मध्ये एशेज क्रीडा श्रृंखला रोमांचकरीं स्थितिं प्राप्तवती। इंग्लैंड दलेन एकाशीत्यधिक द्विशत धावनांकानां लक्ष्यं स्थापितम्। तावत् ऑस्ट्रेलिया दलेन त्रयाणां क्रीडकानां हानिपुरस्सरं 70% धावनांकाः अर्जिताः। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी संयुक्त राज्य अमेरिकायाः मिस्र देशस्य च राजकीय यात्रार्थं प्रस्थितवान्। स्वीय विदेश यात्रायाः प्रथमे चरणे प्रधानमंत्री मोदी संयुक्त राज्य अमेरिकां प्राप्स्यति। मोदिनः यात्रा न्यूयॉर्क इत्यतः आरप्स्यते, यत्र सः बुधवासरे संयुक्त राष्ट्र मुख्यालये अन्ताराष्ट्रिय योग दिवस समारोहस्य नेतृत्वं करिष्यति। एतदनन्तरं प्रधानमंत्री मोदी वाशिंगटन डीसी इत्यत्र गमिष्यति। गुरुवासरे व्हाइट हाउस इत्यत्र प्रधानमंत्रिणः औपचारिकं स्वागतं विधास्यते। तत्र मोदी उच्चस्तरीय वार्तायै राष्ट्रपतिं जो बाइडेन इत्येतं मिलिष्यति। सायं च प्रधानमंत्रिणः सम्मानने राजकीयः रात्रिभोजः आयोक्ष्यते। जून मासिके द्वाविंशे दिने प्रधानमंत्री मोदी संयुक्त राज्य अमेरिकायाः सदनस्य संयुक्तोपवेशनमपि संबोधयिष्यति। अनन्तरं त्रयोविंशे च दिने संयुक्त राज्य अमेरिकायाः उपराष्ट्रपतिं विदेशमन्त्रिणं च मिलिष्यति। स्वकीयानि औपचारिक मेलनानि अतिरिच्य प्रधानमंत्री चितानां समवायानां मुख्य कार्यकार्यधिकारिभिः व्यवसायिभिः अन्य प्रमुखैः सह अपि मिलिष्यति। तत्रैव भारतीय समुदायेन सह मेलनस्य अपि कार्यक्रमः निश्चितः अस्ति। प्रधानमन्त्रिणः एतया यात्रया देशयोः सम्बन्धाः नूतनान् आयामान् प्राप्स्यन्ति। संयुक्त राज्य अमेरिकायाः यात्रायाः अनन्तरं प्रधानमंत्री मोदी मिस्र देशस्य राष्ट्रपतेः अब्देल फतह अल सिसी इत्यस्य निमंत्रणे जून मासिके चतुर्विंशे पञ्चविंशे च दिने मिस्र देशस्य राजकीय यात्रां करिष्यति।
ध्यातव्यमस्ति यत् एषा हि प्रधानमन्त्रिणः मोदिनः प्रथमा मिस्रयात्रा भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अमेरिका यात्रां निध्याय जनेषु उत्साहं दृष्ट्वा अथ यात्रामधिकृत्य विविध क्षेत्रेभ्यः प्राप्यमाणं व्यापकं समर्थनम् अवलम्ब्य जनान् प्रति आभारं प्रकटितवान् अस्ति। प्रधानमन्त्री ट्वीट सन्देशं कृत्वा उक्तवान् यत् कांग्रेस सदस्याः विचारकाः अथ अन्य क्षेत्रैः सम्बद्धाः जनाः मदीयाम् आगामिनीम् अमेरिका यात्राम् आलक्ष्य स्वीयम् उत्साहं प्रदर्शयन्ति। अहं तेभ्यः धन्यवादं ददामि। एतादृशं विविधं समर्थनं भारत संयुक्त राज्य अमेरिकयोः सम्बन्धानां सुदृढतां द्योतयति। प्रधानमन्त्रिणः मोदिनः संयुक्तराज्यामेरिकायाः यात्राम् अवलम्ब्य तत्र उद्योगजगति अपि अत्यन्तम् उत्साहः दृश्यते। फेडेक्स इत्यस्य बहुराष्ट्रिय संयुक्तराज्यामेरिकीय समूहस्य अध्यक्षः मुख्य कार्यकार्यधिकारी च राजा सुब्रह्मण्यम् इत्येषः प्रधानमन्त्रिणः मोदिनः यात्राम् उभाभ्यां देशाभ्यां बृहद् अवसरत्वेन प्रतिपादितवान्। संयुक्त राज्य अमेरिकायाः डॉक्टर इलियट मैक कार्टर नामधेयः हिंदी संस्कृत विद्वान् अपि प्रधानमन्त्रिणः यात्रां विशिष्टां संसूचितवान्। श्री मोदी जी के स्वागत के लिए अमेरिका में जिस तरह की तैयारी की जा रही है वो विश्व में भारत के बढ़ते हुए प्रभाव का प्रमाण है। श्री नरेंद्र मोदी जी का हिंदी के प्रति प्रेम सबको मालूम है। मैं यहाँ अमेरिका में हिंदी शिक्षक के रूप में ये आशा करता हूँ कि उनके सहयोग से अमेरिका में हिंदी शिक्षण के संभावनाएं बढ़ेंगी और भाषा के माध्यम से आपस में सांस्कृतिक संबंध भी नया मोड़ लेंगे। दोनों देशों में आपसी सहयोग हमें एक दूसरे को समझने का बेहतर अवसर, अधिक स्वतंत्रता और नई प्रेरणाएं देगा जो पूरे मानव समुदाय के लिए लाभकारी सिद्ध होगा। योगः लोकानां जीवनस्य किञ्चन अभिन्नम् अङ्गं जायमानमस्ति। समीपवर्तिषु योगशिविरेषु आबालवृद्धाः योगाभ्यासं कुर्वन्तः अवलोक्यन्ते। ध्यातव्यमस्ति यत् श्वः जून मासस्य एकविंशे दिने अन्ताराष्ट्रिय योगदिवसः आचरिष्यते। तद् अवलम्ब्य समग्रे अपि देशे नैके कार्यक्रमाः आयोज्यमानाः सन्ति। अहमदाबादे भगवतः जगन्नाथस्य षट्चत्वारिंशदुत्तरशततमी रथयात्रा अद्य प्रभृति प्रारभते। केन्द्रीयः गृहमन्त्री अमितशाहः भगवतः जगन्नाथस्य मंगलारत्यनुष्ठाने सम्मिलितः अभवत्। जगन्नाथरथयात्रां निध्याय अहमदाबादे सुरक्षायाः सुदृढा व्यवस्था प्रकल्पिता अस्ति। 30 किलोमीटरमितां सुदीर्घरथयात्राम् आलक्ष्य सुरक्षासज्जताः एकमासतः प्रचलन्ति। प्रायः 25,000 आरक्ष्यधिकारिणः सैनिकाः च सुरक्षाव्यवस्थायां नियोजिताः सन्ति। ओडिशा राज्यस्य पुरीनगर्यां श्रीजगन्नाथयात्रायाः पूर्वं केन्द्रीयः रेलमन्त्री अश्विनी वैष्णवः पुरी रेलस्थानके यात्रिभिः सह मेलनं कृतवान्। तत्र रथयात्रा निमित्तं यात्रिभ्यः कृतानां व्यवस्थानां निरीक्षणं कृतवान्। रेलमन्त्री अश्विनी वैष्णवः उक्तवान् यत् श्रीजगन्नाथ रथयात्रायै प्रधानमन्त्रिणः मोदिनः मार्गदर्शने पुरी रेलस्थानके यात्रिभ्यः विशिष्टा व्यवस्था कृता अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।